हरिः ॐ तदेवाग्निस्तदादित्यस्तद्वायुस्तदुचन्द्रमाः तदेव शुक्रं तद्ब्रह्मता आपाः सप्रजापतिः सर्वे निमेखा जज्ञिरे विद्युताः पुरुखादधि नैनमूर्धन्न तिर्यञ्चन्न मध्ये परिजग्रभत न तस्य प्रतिमा अस्ति यस्य नाम महद्यशाः हिरण्यगर्भ इत्येकमाम हिग्गुंसीदित्येकाजस्मान्न जात इत्येकाः हिरण्यगर्भाः समवर्तताग्रे भूतस्य जाताः पतिरेक आसीत् सदाधार पृथिवीन्द्यामुते माङ्कस्मै देवाय हविखाभिधेम जाः प्राणतो निमिखतो महित्वैक इदराजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदाः कस्मै देवाय हविखाभिधेम यस्येमे हिमवन्तो महित्वा यस्य समुद्रगुंरसया सहाहुः यस्येमाः प्रदिशो यस्य बाहू कस्मै देवाय हविखाभिधेम य आत्मदा बलदा यस्य विश्व उपासते प्रशिखन् यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविखाभिधेम मामाहिगुंसिज्जनिताजाः पृथिव्याजो वादिवग्गुं सत्यधर्माभ्यानट यश्चापश्चन्द्राः प्रथमो जजान कस्मै देवाय हविखाभिधेम यस्मान्न जाताः परो अन्यो अस्ति ज आविवेश भुवनानि विश्वा प्रजापतिः प्रजया सगुंरराणस्त्रीणि ज्योतिगुंखिसचते सखोडशी इन्द्रश्च सम्राड्वरुणश्च राजा तौ ते भक्षं चक्रतुरग्र एतम् तयोरहमनुभक्षं भक्षयामि वाग्देवी जुखाणा सोमस्य तृप्यतु सह प्राणेन स्वाहा एकोह देवाः प्रदिशोऽनु सर्वाः ऊर्वोह जाताः स उगर्भे अन्ताः स एव जाताः स जनिह्यमाणाः प्रत्यञ्जनास्तिष्ठति सर्वतो मुखाः यस्माज्जातन्न पुरा किञ्चनैव ज आबभूव भुवनानि विश्वा प्रजापतिः प्रजया सगुंरराणस्त्रीणि ज्योतिगुंखिसचते सखोडशी
जे नद्यौरुग्रा पृथिवी च दृढा जेन स्वस्तभितं जे ननाकाः जो अन्तरिक्षे रजसोऽभिमानाः कस्मै देवाय हविखा विधेम जङ्क्रन्दसि अवसातस्तभाने अभ्यैक्षेतां मनसारे जमाने जत्राधिसूर उदितोऽभिभाति कस्मै देवाय हविखा विधेम आपोह जद्बृहतीर्जष्टिदापाः आपोह जद्बृहतीर्विश्वमा यन्गर्भं दधाना जनयन्तीरग्निम् ततो देवानाग्निसमवर्तता सुरेकाः कस्मै देवाय हविखा विधेम जष्टिदापो महिना पर्जपश्यद्दक्षं दधाना जनयन्तीर्जज्ञम् जो देवेक्वधिदेव एक आसीत् कस्मै देवाय हविखा विधेम वेनस्तत्पश्यन्निहितं गुहा सद्यत्र विश्वं भवत्येकनीडम् तस्मिन्निदग्गुंसञ्चब्बिचैति सर्वग्गुंस ओताः प्रोतश्चब्बिभूः प्रजासु प्रतद्वोचेदमृतन्नुविद्वान् गन्धर्वो धामबिभृतं गुहासत् त्रीणि पदानि निहिता गुहास्यजस्ता निवेद स पितुः पिता सत् स नो बन्धुर्जनिता सविधाता धामा निवेद भुवना निविश्वा जत्र देवा अमृतमानशानास्त्रेतीये धामन्नध्यैरयन्त परीत्य भूतानि परीत्य लोकान् परीत्य सर्वाः प्रदिशो दिशश्च उपस्थाय प्रथमजामृतस्यात्मनात्मानमभिसंविवेश परिद्यावा पृथिवी सदयित्वा परिलोकान् परिदिशाः परिस्वाहा रेतस्य तन्तुं विततं विचृत्य तदपश्यत्तदभवत्तदासीत् सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् स निम्मेधामयासि खग्मुस्वाहा जाम्मेधान् देवगणाः पितरश्चोपासते तया मामद्यमेधयाग्ने मेधा विनङ्कुरुस्वाहा मेधां मे वरुणो ददातु मेधामग्निः प्रजापतिः मेधामिन्द्रश्च वायुश्च मेधान् धाता ददातु मे स्वाहा
इदं मे ब्रह्मचक्षतरञ्चोभे श्रियमश्नुताम् मयि देवा दधतु श्रियमुत्तमान् तस्यै ते स्वाहा। हरिः ॐ अस्याजरासाः